अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। ईशावास्योपनिषदि तृतीयो मंत्रः तस्य अनुवर्तनभागः अन्तिमो भागः यद्वा इति पक्षान्तरस्य निरूपणम्। सुबोधिन्यां योगिवर्यः गोपालानन्दस्वामिनः स्वामिवर्यः यद्वा इत्येवं रूपेण व्याख्यानान्तरमपि दर्शयति। असुर्या नाम ते लोका अन्धेन तमसावृताः। लोकाः असुर्याः। लोकाः इति चेत् के लोकस्तु भुवने जने लोक्यन्ते अनुभूयन्ते इति लोकाः। लोक्यन्ते अनुभूयन्ते इति लोकाः। लोकाः के एते एव विभिन्न जन्मानि तथा कर्मफलरूपा योनयः एव लोकाः। भिन्न भिन्न रूपेण जन्म प्राप्य समागताः इमे सर्वेपि देवतिर्यं मनुष्य रूपेण विद्यमानाः। देवतिर्यं मनुष्य स्थावर रूपेण विद्यमानाः विभिन्नाः कर्मफलरूपाः योनयः। एते लोकाः एव असुर्याः। अस्माकम् आत्मज्ञानं नास्ति, अत एव वयं मनुष्यरूपेण जन्म प्राप्य अत्र वर्तामहे। एतेषां प्राणिनां कृते आत्मज्ञानं नासीत्, अत एव एते तिर्यग्रूपेण अत्र जन्तुरूपेण वर्तन्ते। कृमिकीटादयोपि एवमेव। तावत् किं स्थावराण्यपि इमानि पर्वतमहीधरादिरूपेण पाषाणरूपेण भवनादिरूपेण इष्टिकादिरूपेण रेति इति उच्यते खलु सिकताः तद्रूपेण भिन्न भिन्न रूपेण इमाः अत्र वर्तन्ते। विभिन्नाः योनयः स्थावरयोनयः अत्र वर्तन्ते। एते सर्वेपि असुर्याः आत्मज्ञानविधुराः। आत्मज्ञानविधुराणां विभिन्न योनिषु जन्म प्राप्तानां समेषां सर्वेषां कृते अयं लोकः असुर्याः लोकाः। यत् तेषाम् उपभोग्याः अस्माकं सर्वेषां यत् लोकानां कृते जनानां कृते भूतजातानां कृते देवतिर्यं मनुष्य स्थावररूपेण विद्यमानानां कृते इमाः असुर्याः लोकाः उपभोगाय अस्मत्कृते प्रदत्ताः लोकाः। यस्मिन् तमसि न आत्मापि लक्ष्यते तदन्धं तमः। अथ तु अन्धं तमः एव लोके विषयभोगः एव अधिकः। विषयैः शब्दस्पर्शरूपरसगन्धादिभिः पूर्णरूपेण अयं लोकः आवृतः। अतः तमः एव अन्धं तमः। आत्मापि न लक्ष्यते। तच्च आत्मस्वरूप अज्ञानं। यद् आत्मस्वरूपं न जानीमः वयम् आत्मानं न जानीमः। अतः एव अहमेव देवः अहमेव मनुष्यः देवोऽहं मनुष्योऽहम् इति अहंभावेन इदं पाञ्चभौतिकं देहमेव अहमिति जानीमः। देवोऽपि तदीयम् एव देहम् अहम् इत्येवं रूपेण जानाति। तिर्यग्जन्तवः तु स्वतः स्वकीयं शरीरमेव अहम् इत्येव ज्ञात्वा स्वां विहाय अन्यत् किमपि नास्ति।
अन्यत् किमपि आयाति चेत् तन् पूर्णरूपेण नाशयित्वा भक्षयत्येव। ते यज्जन्तवः तु दृष्टाः एव। इदानीं मनुष्याः एव एवं रूपेण वर्तन्ते इति चेत् ते किमुत? अतः अन्धन्तमः एव अत्र वर्तते, गाढान्धन्तमः। अतः देवोऽहं मनुष्योऽहम् इति विपरीतज्ञानेन इमे आविष्टाः आवृताः आत्मज्ञानविधुराः आत्महनः जनाः। सुखभोगलालसया अत्रत्य अंधतमसा आवृताः देवोऽहम् अहम् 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 इत्येवं रूपेण इव अहंभावेनैव पूर्णरूपेण आवृताः आत्मज्ञानरहिताः इमे एते विपरीतज्ञानिनः। विपरीतं ज्ञानं कुत्र? आत्मनि आत्मज्ञानं नास्ति। आत्मभिन्ने पाञ्चभौतिके देहे आत्मज्ञानम्। आत्मनि आत्मज्ञानं नास्ति। आत्मभिन्ने तिर्यग्जन्तुशरीरे तिर्यग्जन्तूनां कृते अहंभावः। आत्मनि अहंभावो नास्ति। आत्मभिन्ने देवशरीरे देवानां कृते अहंभावः। अतः इन्द्रः अहम् इत्येवं रूपेण, वायुः अहमेव ज्येष्ठः इत्येवं रूपेण, वरुणः अहं ज्येष्ठः, यावत्पर्यन्तम् अहं वृष्ट्यादिकं न यच्छामि एते सर्वेपि नष्टाः एव भवन्ति। अतः ममैव पूजनं यभिः सर्वैः अपि सर्वदा जलार्थं तु कार्यमेव इति सः चिन्तयति। स्वकीयं जलीयमेव शरीरं श्रेष्ठम् इत्येवं रूपेण सम्भाव्य सः इतस्ततः भ्रमति। वयमपि भ्रमामः एवमेव। एते तिर्यग्जन्तवः अपि एवमेव। पाषाणादि पर्वतादि स्थाणवः तेषां कृते ज्ञानं नास्ति, अतः ते अहम् अहम् इत्येवं रूपेण न वदन्ति, परन्तु एकत्र स्थिराः। तावान् तमोरूपस्य आवेशः तत्र स्वकीयं ज्ञानमपि किञ्चिदपि प्रफुल्लितं न भवति। इतोपि अस्मदपेक्षया तु सहस्रकोटि अनन्तरमेव तेषां कृते पुनः जीवसम्बन्धादयः, विवेकादयः, ज्ञानादयः ते कदा सस्यरूपेण वा जलरूपेण वा सरीसृपरूपेण वा जन्तुरूपेण कृमिरूपेण प्राणिरूपेण अनन्तरं खलु मनुष्यरूपेण समागच्छन्ति। विवेकिनो भवन्ति, देवादीनाम् उपासनं कुर्वन्ति। अतः गाढ अन्धतमसा इमे लोकाः आवृताः। असुर्यानामते लोका अन्धेन तमसावृताः तागस्ते प्रेत्याभिगच्छन्ति। एते सर्वेपि इतः प्रेत्य आत्महनः जनाः किं कुर्वन्ति? नरकमेव प्राप्नुवन्ति। विपरीतज्ञानं तेन आविष्टाः तादृशानि नानाविध जन्मानि अभिगच्छन्ति। जन्मानि एते भिन्न भिन्न जन्मानि एते प्राप्नुवन्ति। अविवेकिनः खलु, न जानन्ति खलु, ज्ञानमेव नास्ति केषाञ्चित् कृते तु। अतः एवमपि एतस्य मन्त्रस्य व्याख्यानं कृत्वा उपपादनं कृत्वा दर्शयितुं शक्यते इति दर्शयन्ति। आत्महनः जनाः तादृश योन्यादिकमेव एते प्राप्नुवन्ति, अभिगच्छन्ति। प्रेत्य इतः प्रेत्य तान् एव लोकान्, योनीन्, स्थानान्, तामसिकान् लोकान् एते प्राप्नुवन्ति, अभिगच्छन्ति। आत्मज्ञानविधुराः अतः इतः गच्छन्ति चेदपि पुनः अत्रैव आगच्छन्ति इत्यपि अस्य मन्त्रस्य व्याख्यानं कृत्वा
अर्थोपपादनं कर्तुं शक्यते इति दर्शयति। असुर्यानां मते लोका अन्धेन तमसावृताः तागस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। अथ चतुर्थो मन्त्रः। अनेजते कम्मनसो जवीयो नैनद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतोऽन्यानत्येति तिष्ठत्तस्मिन् अपोमादरिष्वादधाति। विरोधाभासमुखेन ब्रह्मणो वैलक्षण्यं दर्शयति। एषः लोकः असुर्याः लोकः। एतदपेक्षया तु एतत् परं ब्रह्म यद्वर्तते तत् सर्वथा विरुद्धम्। एते अनेके विविधयोनिं प्राप्ताः इमे जीवाः अनेके देवतिर्यं मनुष्यस्थावरादिरूपेण अस्मिन् लोके एव गाढान्धतमो भूयिष्ठे लोके एव अत्रैव अटन्ति। परन्तु परमपुरुषः एतदपेक्षया सर्वथा भिन्नः। सः एकः। सः अनेजत् एकं ये सर्वत्र वर्तते, अतः सर्व कुत्रापि न गच्छति। न एजति, एज्ड कंपने कपड़ा नास्ति खलु, विभु खलु परमात्मा। सब जगह में है तो कहाँ हिलेगा? हिलने का जगह ही नहीं है बाकी। हिलना तो उसके अंदर ही हिलना। बोलते हैं ना कभी कभी, आपको चलना है तो ये मंदिर में ही चलना, बाहर नहीं जाना। चलना है तो प्रकोष्ठ में ही चलना, बाहर नहीं चलना। भगवान हम कहाँ जाए? यहाँ ही। अत्रैव अंतर्यामी रूपेण अटति, अत्रैव विभु रूपेण अटति। विभवावतार प्राप्नोति खलु रामकृष्णादि रूपेण। यतोहि सः सर्वव्याप्तः, सर्वत्रापि पूर्णरूपेण व्याप्तः विभुः। उनका व्याप्ति नहीं है, वो पहुँचे नहीं है, ऐसा कोई भी जगह नहीं है। अणु रेणु तृण काष्ठादिकं सर्वमपि अन्तः बहिश्च व्याप्य नारायण स्थितः, है ना। अतः अनेजत् एकम्। अत्यन्तं जवीयः। जवीयः नाम जवो नाम वेगः। जवीयः नाम वेगवान। कितना वेगवान माने? सबसे ज़्यादा वेगवान भाई। आप 500 मीटर दौड़ते तो 600 मीटर। आप नहीं भैया, भवता मनः यावद्धावति तदपेक्षया भी अयं वेगवान जवीयः। मनोवेगः सर्वेषां वेगेषु अधिको वेगः, है ना। कितना किलोमीटर स्पीड है? इतना बोल भी नहीं सकते, इतना बहुत फास्ट है। कैसे? देखो, मैं अभी यहाँ 2 सेकेंड, मेरा मन अमेरिका चला गया। कितना किलोमीटर स्पीड में गया होगा? एक क्षण में चला गया। हमारा लंदन में सवाना गुरुकुल में मेरा मन अट रहा है। अमेरिका में सवाना गुरुकुल में मेरा मन दौड़ रहा है। उनका मन तो लंदन का सत्संगी है, उनके पीछे चल रहा है। कितना है? अति अत्यंतम जवीया।
कोई गाड़ी हो, फ्लाइट हो, रॉकेट हो, उसका इतना स्पीड है पर आवर, ऐसा आप बोल सकते हैं, परंतु इसका तो इतना स्पीड है पर सेकंड, ऐसा भी नहीं बोल सकते। यत् अत्यंतं जवीयं मनः तस्य जवापेक्षयापि अधिकं जवः तस्य एकस्य परमपुरुषस्य कृते। मनसोऽपि जवीयः। कैसे भैया, कैसे? देखो, भवतां मनः सवानागतं खलु इदानीं, भवत् मनः सवानागमनात् पूर्वमेव तत्र तो परमात्मा आसीदेव, अस्ति एव खलु, सर्वत्र व्याप्तः। आपका मन दौड़ के वहाँ पहुँचने से भी पहले भगवान वहाँ प्राप्त कर दिया होता है, कर लिए होते नहीं। इतः बहिः भवान् गच्छति, तदाभ्यन्तरे भगवान् तु तत्र गतवान् एव, यतोहि सर्वव्याप्तः सः। अतः सः विष्णुः विष्णुर्व्याप्तौ व्याप्नोति इति विष्णुः, है ना। इतना व्याप्ति है उनका व्याप्ति नहीं है ऐसा जगह कहीं है ही नहीं। अतः सः मनसो जवीयः। विरुद्ध है। अनेजत ऐसा बोल, ये जो कंपन है, न एजति इति अनेजत, हिलेगा भी नहीं परंतु मन से भी अधिक वेगवान है। हो सकता है आप हिलते नहीं तो यहाँ से वहाँ पहुँच सकते हैं। अस्माकं कृते यत् न घटते तत् भगवत् कृते घटते। अतः सः भगवान अघटित घटना समर्थः। यन्न घटते लोके तदपि तत्र घटते। जो असंभव है वो वहाँ संभव है। यही विरुद्ध धर्म भगवान में हो सकता है, परम पुरुष में हो सकता है। अनेजत मनसो जवीयः। देखो, नैनद्देवा आप्नुवन् पूर्वमर्षत् येन तु देवाः अपि न आप्नुवन्। यद्यपि देवों से भी पहले ही ये है भगवान, है या नहीं? क्योंकि उनका भी सर्जक वही है तो भी वो उनसे ही आए तो भी वो देवताओं उनको नहीं जानते हैं, नहीं प्राप्त किए, इसलिए तो हमारे साथ यहाँ है ना। हम उसका प्रार्थना करते हैं, हमारा इच्छा वो पूर्ण करते हैं। परस्परम भावयन्तः श्रेयः परमवाप्स्यथा, ऐसा भगवान बोल दिया। देवान् भावयतो भावयतानेन ते देवा भावयन्तु वः। मैं इतना देवताओं को सर्जन किया हूँ, आप अपना भाव उनको व्यक्त कीजिए तो वो अपने ऊपर वो भाव व्यक्त करेगा, तो आपका जो जो चाहिए वो सब देते रहेंगे। रहना है तो कुछ तो चाहिए। कोई वडील संत आके बोलते हैं ना, यहाँ पर छोटे संत को बोलते हैं, अरे भैया ये मेरा नया छोटा संत है, तो इसको बोल देना ये आपके साथ अभी रहेगा, आप उनका सेवा करते रहो, वो आपके ऊपर राजीपो दिखाते रहेंगे। परस्परम भावयन्तः श्रेयः परमवाप्स्यथा। सेवा करते करते रहो, वो आपको मार्गदर्शन करते करते रहेंगे, आप धीरे धीरे आगे बढ़ो। एवं भगवान देवताओं को भी सृजन करके देवताओं को हमारे लिए अनुग्रह करने के लिए बोले, और हमें बोले कि आप अपना अच्छा भाव उनको दिखाइए, पूजा कीजा वगैरह करो, राजी करो। तो राजीपो तमे एने व्यक्त करो तो ये राजीपोथी तुम्हारे ऊपर बरसाते है ना।
यद्यपि देवाः अस्माकमपि पूर्वमेव विद्यमानाः, पूर्वमर्षत्, पूर्वकालादेव एते ऋषिरूपेण विद्यमानाः परमपुरुषस्य साक्षात्कारं कर्तुम् उद्युक्ताः सन्तः उपासनादिषु रताः ते पूर्वमेव विद्यन्ते, तथापि ते देवाः तं न प्राप्तवन्तः। नैनत् देवाः आप्नुवन्, येनत् परं ब्रह्म देवाः न आप्नुवन्, पूर्वमर्षदपि न आप्नुवन्। जो ही उसको प्राप्त करने के लिए दौड़ेगा, जो दौड़ेगा उसको पकड़ना ऐसा करके, तो वो पहुंचने से पहले वो वहां पहुंच जाएगा। तद्धावतो अन्यानत्येति तिष्ठत्, तद्धावतः अन्यान् अत्येति, अन्यान् धावतः अन्यान्, जो दौड़ रहे हैं उनके लिए। वहीं जंगल जाके वहाँ पर उपासना करके भगवान को प्राप्त करूँगा ऐसा ध्रुव ने बोला, तो भगवान जाके वहाँ बैठ गए। तद्धावतो अन्यान् अत्येति, तस्मिन् अपोमातरिष्वा दधाति। तस्मिन् अपः जलं, मातरिष्वा वायुः, पंचभूतादिकं निखिलमपि धारितं भवति। तस्मिन् सति एतत् अस्माकं धारणं कर्तुं शक्नोति। यहाँ जल है या नहीं, वायु है, परंतु ये सब तभी ही हमारा धारण कर पाएगा जब वो परम ब्रह्म उसमें है। तस्मिन् सति, वो है तो एते सर्वेपि कार्यं कुर्वन्ति, एते सर्वेपि अस्माकं धारणं कुर्वन्ति, पोषणं कुर्वन्ति। भगवान ही नहीं है, परमतत्व नहीं है, तो पृथ्वी तेजो वायुवादि जो भी पंचभूत है वो भी हमारा धारण नहीं कर पाएगा। तदत्र सुबोधिनी भाष्यम योगिराट गोपालानंद स्वामी वर्यस्य तदेकवारं पारायणं कुर्मः, अनन्तरं भाष्यस्य आलोकनमपि क्रमशः कर्तुं प्रयतामहे। अनेजत् मनसो जवीयः अत एव एकं पूर्वमर्षत् तत् येन देवानाप्नुवन् तत्तिष्ठदेव धावतो अन्यान् अत्येति तस्मिन्नवस्थितो मातरिष्वा अपोदधाति। अनेजत् येजुकम्पने अकम्पमानमित्यर्थः। कम्पमानमपि मनसो जवीयः वेगवत् नहि मनोवेगस्याप्यगोचरं नाम किमपि ब्रह्मदूतस्याप्यगोचरं तदुपचर्यते ततो जवीयः इति। अधिकजवो मन्दजवेन न खलु गृह्यते। यद्वा वेगस्य प्रयोजनं हि प्राक् सन्निधिः संकल्पवेगेन क्वचित् सन्निधत्ते तत्तदेशे प्रागेव ब्रह्मतत्त्वं सन्निहितं विभुत्वात् तदुच्यते सजवीय इति। पूर्वमर्षत् प्रागेव प्राप्तं येन ब्रह्म देवाः ब्रह्मादयः नाप्नुवन् नाधिगतवन्तः। प्रथमतः देशविशेषं प्राप्तं पश्चात् तं देशमभिगन्तारो हि लभन्ते। सर्वदैवान्तर्यामिस्वरूपेण सन्निहितमेतद्ब्रह्म तु पश्चात्तना ब्रह्मादयो न जानन्त्यविद्यान्धाः। तद्यथा हिरण्यनिसन्निहितम् अक्षेत्रज्ञा उपरि परिसञ्चरन्त इति भावः। तद्ब्रह्मदावतो अन्यान् गरुडादीन् अपि अत्येति अतिक्रामति। तदग्रे पारायणं कृत्वा अग्रिमे वर्गे आलोकयामः। जय श्री स्वामी। या तो ये पारायण पूर्ण कर दें, 2 ही मिनट में हो जाएगा।
यतो यतो धावत् कश्चित् ततस्ततः कश्चित् ततस्ततः परस्तादपि इदं ब्रह्मतत्त्वं व्यापृतमिति भावः तस्मिन् ब्रह्मणि अवस्थितः विशेषः मातरिश्वा वायुः अपहायमुपलक्षणं महीमहार्णवादिकमखिलं दधाति धत्ते इदमप्याश्चर्यं यत् वायुः तस्मिन् ब्रह्मणि स च धारणानुगुणकाठिन्यरहितोऽपि भुवनं धत्ते इति ब्रह्मावधृतो वायुः तदा हितशक्तिको जगद्धत्ते इति भावः तथा च वचनं द्यौस्तचन्द्रार्कनक्षत्रं खन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः इति अनेन विचित्रशक्तियोगोदर्शितः यद्वा प्रथममन्त्रे व्यापकतया वर्णितस्य ईशस्य व्याप्याद्वैलक्षण्यमाहानेति व्याप्यमिदं जगत्कल्पमानं स्वरूपात् स्वभावात् प्रत्यवत् व्यापकं ब्रह्म तु स्वरूपतः तत्स्वभावतो वा न कम्पते इति चेन्नच्यवति इत्यर्थः स्वरूपतः स्वभावतो वा न विकरोति इत्येतत् व्याप्यमिदं जगन् नानाव्यापकं तु ब्रह्म एकं सजातीयद्वितीयरहितं न च व्याप्य जगति मनसः अपि अगोचरं नाम किञ्चित् व्यापकं तु ब्रह्म मनसोऽप्यगोचरम् अपरिच्छिन्नत्वात् तदिदमुच्यते मनसो जवीय इति पूर्ववर्षत् वेगवतो मनसः पूर्वमेव वर्षत् गतं ततोऽपि वेगवत् तस्याप्यगोचरमित्युक्तं भवति येन तु ईदृशं ब्रह्मदेवाः इन्द्रियाणि नाप्नुवन्नाध्यगच्छन् मनसो अगोचरो तस्मिन्निन्द्रियाणां का वार्ता इति भावः तत् ब्रह्म तिष्ठते क्वचित् स्थितमेव तद्देशे सम्बद्धं सदेवेदि यावत् ततो धावतो ज्ञानत्येति अतिक्रम्य वर्तते व्यवहितदूरदेशसम्बन्धि भवतीति यावत् इदं हि परिच्छिन्नस्य न घटते तत्सर्वदेशसम्बन्धिरूपं विभुत्वं वैलक्षण्यमुक्तं मातरिश्वा अपो दधाति यत् तदपि तस्मिन् निरवलम्बे आकाशे पाथः प्रभृति बिभर्ति इत्येतदपि वस्तुतः सर्वात्मनि तस्मिन्नेव सर्वापि विधरणशक्तिः तस्मिन्नेवेति यावत् एतेन व्याप्तैः फलं विधरणमुक्तं यद्वा मातरिश्वा अपो दधाति इति यत्तदपि तस्मिन् ईश्वरे सति ईशितुः भयात् वायुः इदं ग्रहनक्षत्रादिकमप्रकीर्णं धत्ते भीषास्मात् वातः पवते भीषोदेति सूर्यः इति श्रुतेः इति भावः उक्तमेवार्थं मुखान्तरेण उपदिशति तदेजदिति तदग्रिमेव। जय श्री Yes,